प्रियप्रेक्षकाः, अत्र चतुर्ग्रहयोगविषयचर्चा एव अहं करोमि। अस्यां चर्चायाम् आगताः ग्रहाः के भवन्ति? अत्र त्रयः शुभग्रहाः, एकः पापग्रहश्च आगच्छन्ति। अत्र शुभग्रहाः बुधः, गुरुः, शुक्रश्च, पापग्रहः शनिश्च। येषां संयोगे तीव्रसंयोगे इति आचार्यः अत्र सूचितवान्। येषां संयोगे जातः नरः कीदृशः भवति इति अत्र कल्याणवर्मा विशदीकरोति। प्रथमतः भवन्तः श्लोकमिमं पठन्तु। मेधावी श्राद्धरतो रामासक्तो विधेयभृत्यश्च बुध जीवशुक्र सौरैः एकस्थैः तीव्रसंयोगे। अत्र श्लोकेऽस्मिन् जातः नरः मेधावी भवति। मेधा अस्य अस्ति इति मेधावी, सः बुद्धिशाली भवति, सः प्रतिभायुक्तः भवति इत्यर्थः। पुनः सः श्राद्धरतः भवति। श्राद्धे रतः श्राद्धरतः, अस्य श्राद्धकर्मणि रतिः अस्ति, वासना अस्ति। सः स्वीयरूपेण सः श्राद्धकर्मणि आचरति। देवालयेषु गत्वा श्राद्धदिनेषु सः श्राद्धकर्मणि तत्परः भवति इति एकः अर्थः। अपरः अर्थः, सः श्राद्धकर्मणि परेषां कृते आचरति। आचार्यः भूत्वा श्राद्धकर्मणि सः रतः अस्ति, अस्य वेतनं च लभते। अस्य देवालयेषु श्राद्धकर्माणि आचरन्तः बहवः जनाः देवालयेषु सन्ति। से अमावास्यां तिथ्यां च वार्षिककर्कटक अथवा तुला अथवा कुम्भ मासेषु जनबाहुल्ये तत्र जनानां बाहुल्यानि सन्ति। तत्समये सः आचार्यरूपेण श्राद्धकर्म करोति, अस्य वेतनं च लभते इत्यर्थः। पुनः सः रामासक्तः भवति, सः रामायाम् आसक्तः भवति, सः स्त्रीषु अस्य आसक्तिः विद्यते। पुनः सः विधेयभृत्यः भवतिश्च। विधेयः भृत्यः विधेयभृत्यः, सः उत्तमभृत्यरूपेण सः शोभते। स्वयजमानानां स्वामिनां विश्वासम् आर्जयित्वा उत्तमभृत्यरूपेण सः प्रशोभते इत्यर्थः। श्लोकोऽयं 17 अध्यायस्य अन्तिमश्लोकः भवति। अतः अत्र चतुर्ग्रहयोगनिरूपणविषयः समाप्तः अस्ति। धन्यवादः।